श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। पुनरावृत्ततोयां च ददर्श समहाकपिः। पुनरावृत्ततोयां च ददर्श समहाकपिः। प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थिताम्। प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थिताम्। पुनरावृत्ततोयां च ददर्श समहाकपिः। प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थिताम्। तस्या दूरा च पद्मिन्यो नानाद्विजगणायुताः। तस्या दूरा च पद्मिन्यो नानाद्विजगणायुताः। ददर्श हरिशार्दूलः हनुमान् मारुतात्मजः। ददर्श हरिशार्दूलः हनुमान् मारुतात्मजः। तस्या दूरा च पद्मिन्यो नानाद्विजगणायुताः। ददर्श हरिशार्दूलः हनुमान् मारुतात्मजः। कृत्रिमां दीर्घिकां चापि पूर्णां शीतेन वारिणा। कृत्रिमां दीर्घिकां चापि पूर्णां शीतेन वारिणा। मणिप्रवारसोपाना मुक्ता सिकतशोभिता। मणिप्रवरसोपाना मुक्ता सिकतशोभिता। कृत्रिमां दीर्घिकां चापि पूर्णां शीतेन वारिणा। मणिप्रवरसोपाना मुक्ता सिकतशोभिताम्। विविधैर्मृगसङ्घैश्च विचित्रां चित्रकाननाम्। विविधैर्मृगसङ्घैश्च विचित्रां चित्रकाननाम्। प्रासादैः सुमहद्भिश्च निर्मितैर्विश्वकर्मणा। प्रासादैः सुमहद्भिश्च निर्मितैर्विश्वकर्मणा। विविधैर्मृगसङ्घैश्च विचित्रां चित्रकाननाम्। प्रासादैः सुमहद्भिश्च निर्मितैर्विश्वकर्मणा। कृत्रिमैकाननैश्चापि सर्वतः समलङ्कृताम्। कृत्रिमैकाननैश्चापि सर्वतः समलङ्कृताम्। ये केचित् पादपास्तत्र पुष्पोपगफलोपगाः। ये केचित् पादपास्तत्र पुष्पोपगफलोपगाः।
कृत्रिमैकाननैश्चापि सर्वतः समलङ्कृताम् ये केचित्पादपास्तत्र पुष्पोपगफलोपगाः विचित्रा संवृता वृक्षाः विचित्रा संवृता वृक्षाः प्रदीप्ता इव सर्वतः प्रदीप्ता इव सर्वतः विचित्रा संवृता वृक्षाः विचित्रा संवृता वृक्षाः प्रदीप्ता इव सर्वतः प्रदीप्ता इव सर्वतः पुन्नाग सप्तपर्णाश्च पुन्नागा सप्तपर्णाश्च चम्पकोदालकास्तथा चम्पकोदालकास्तथा पुन्नाग सप्तपर्णाश्च पुन्नागा सप्तपर्णाश्च चम्पकोदालकास्तथा चम्पकोदालकास्तथा विचित्रा संवृता वृक्षाः प्रदीप्ता इव सर्वतः पुन्नागा सप्तपर्णाश्च चम्पकोदालकास्तथा सच्छत्रा सवितर्दिकाः सच्छत्रा सवितर्दिकाः सर्वे सौवर्णवेदिकाः सर्वे सौवर्णवेदिकाः सच्छत्रा सवितर्दिकाः सच्छत्रा सवितर्दिकाः सर्वे सौवर्णवेदिकाः सर्वे सौवर्णवेदिकाः लता प्रतानैर्बहुभिः लता प्रदानैर्बहुभिः पर्णैश्च बहुभिर्वृताम् पर्णैश्च बहुभिर्वृताम् लता प्रतानैर्बहुभिः लता प्रदानैर्बहुभिः पर्णैश्च बहुभिर्वृताम् पर्णैश्च बहुभिर्वृताम् सच्छत्रा सवितर्दिकाः सर्वे सौवर्णवेदिकाः लता प्रदानैर्बहुभिः पर्णैश्च बहुभिर्वृताम् काञ्चनीं शिंशुपामेकाम् काञ्चनीं शिंशपामेकाम् ददर्श हनुमान् कपिः ददर्श हनुमान् कपिः काञ्चनीं शिंशपामेकाम् काञ्चनीं शिंशपामेकाम् ददर्श हनुमान् कपिः ददर्श हनुमान् कपिः वृतां हेममयीभिस्तु वृतां हेममयीभिस्तु वेदिकाभिः समन्ततः वेदिकाभिः समन्ततः वृतां हेममयीभिस्तु वृतां हेममयीभिस्तु वेदिकाभिः समन्ततः वेदिकाभिः समन्ततः काञ्चनीं शिंशपामेकाम् ददर्श हनुमान् कपिः वृतां हेममयीभिस्तु वेदिकाभिः समन्ततः सोपश्यद्भूमिभागांश्च सोपश्यत् भूमिभागांश्च गर्तप्रस्रवणानि च गर्तप्रस्रवणानि च सोपश्चाद्भूमिभागांश्च सोपश्यत् भूमिभागांश्च गर्तप्रस्रवणानि च गर्तप्रस्रवणानि च सुवर्णवृक्षानपरान् सुवर्णवृक्षानपरान् ददर्श शिखिसन्निभान् ददर्श शिखिसन्निभान् सुवर्णवृक्षानपरान् सुवर्णवृक्षानपरान् ददर्श शिखिसन्निभान् ददर्श शिखिसन्निभान् सोपश्यत् भूमिभागांश्च गर्तप्रस्रवणानि च सुवर्णवृक्षानपरान् ददर्श शिखिसन्निभान् तेषां द्रुमाणां प्रभया तेषां द्रुमाणां प्रभया मेरोरिव दिवाकरः मेरोरिव दिवाकरः तेषां द्रुमाणां प्रभया तेषां द्रुमाणां प्रभया मेरोरिव दिवाकरः मेरोरिव दिवाकरः अमन्यत तदा वीरः अमन्यत तदा वीरः काञ्चनोऽस्मीति वानरः काञ्चनोऽस्मीति वानरः अमन्यत तदा वीरः अमन्यत तदा वीरः काञ्चनोऽस्मीति वानरः काञ्चनोऽस्मीति वानरः तेषां द्रुमाणां प्रभया मेरोरिव दिवाकरः अमन्यत तदा वीरः काञ्चनोऽस्मीति वानरः
तां काञ्चनैस्तरुगणैः तां काञ्चनैस्तरुगणैः मारुतेन च वीजिताम् मारुतेन च वीजितां तां काञ्चनैस्तरुगणैः तां काञ्चनैस्तरुगणैः मारुतेन च वीजिताम् मारुतेन च वीजितां किङ्किणीशतनिर्घोषाम् किङ्किणीशतनिर्घोषां दृष्ट्वा विस्मयमागमत् दृष्ट्वा विस्मयमागमत् किङ्किणीशतनिर्घोषाम् किङ्किणीशतनिर्घोषां दृष्ट्वा विस्मयमागमत् दृष्ट्वा विस्मयमागमत् तां काञ्चनैस्तरुगणैः मारुतेन च वीजितां किङ्किणीशतनिर्घोषां दृष्ट्वा विस्मयमागमत् सपुष्पिताग्रां रुचिरां सपुष्पिताग्रां रुचिरां तरुणाङ्कुरपल्लवां तरुणाङ्कुरपल्लवां सपुष्पिताग्रां रुचिरां सपुष्पिताग्रां रुचिरां तरुणाङ्कुरपल्लवां तरुणाङ्कुरपल्लवां तामारुह्य महाबाहुः तामारुह्य महाबाहुः शिंशपां पर्णसंवृतां शिंशपां पर्णसंवृतां तामारुह्य महाबाहुः तामारुह्य महाबाहुः शिंशपां पर्णसंवृतां शिंशपां पर्णसंवृतां सपुष्पिताग्रां रुचिरां तरुणाङ्कुरपल्लवां तामारुह्य महाबाहुः शिंशपां पर्णसंवृताम् इतो द्रक्ष्यामि वैदेहीं इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् रामदर्शनलालसाम् इतो द्रक्ष्यामि वैदेहीं इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् रामदर्शनलालसाम् इतश्चेतश्च दुःखार्ताम् इतश्चेतश्च दुःखार्ताम् सम्पतन्तीं यदृच्छया सम्पतन्तीं यदृच्छया इतश्चेतश्च दुःखार्ताम् इतश्चेतश्च दुःखार्ताम् सम्पतन्तीं यदृच्छया सम्पतन्तीं यदृच्छया इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् इतश्चेतश्च दुःखार्ताम् सम्पतन्तीं यदृच्छया अशोकवनिका चेयम् अशोकवनिका चेयम् दृढं रम्या दुरात्मनः दृढं रम्या दुरात्मनः अशोकवनिका चेयम् अशोकवनिका चेयम् दृढं रम्या दुरात्मनः दृढं रम्या दुरात्मनः चम्पकैश्चन्दनैश्चापि चम्पकैश्चन्दनैश्चापि वकुलैश्च विभूषिता बहुलैश्च विभूषिता चम्पकैश्चन्दनैश्चापि चम्पकैश्चन्दनैश्चापि वकुलैश्च विभूषिता बहुलैश्च विभूषिता अशोकवनिका चेयम् दृढं रम्या दुरात्मनः चम्पकैश्चन्दनैश्चापि बहुलैश्च विभूषिता इयं च नलिनी रम्या इयं च नलिनी रम्या द्विजसङ्घनिषेविता द्विजसङ्घनिषेविता इयं च नलिनी रम्या इयं च नलिनी रम्या द्विजसङ्घनिषेविता द्विजसङ्घनिषेविता इमां सा राममहिषी इमां सा राममहिषी ध्रुवमेष्यति जानकी ध्रुवमेष्यति जानकी इमां सा राममहिषी इमां सा राममहिषी ध्रुवमेष्यति जानकी ध्रुवमेष्यति जानकी इयं च नलिनी रम्या द्विजसङ्घनिषेविता इमां सा राममहिषी ध्रुवमेष्यति जानकी सा रामा राममहिषी सा रामा राममहिषी राघवस्य प्रिया सती राघवस्य प्रिया सती सा रामा राममहिषी सा रामा राममहिषी राघवस्य प्रिया सती राघवस्य प्रिया सती वनसञ्चारकुशला वनसञ्चारकुशला ध्रुवमेष्यति जानकी ध्रुवमेष्यति जानकी वनसञ्चारकुशला वनसञ्चारकुशला ध्रुवमेष्यति जानकी ध्रुवमेष्यति जानकी
सा रामा राममहिषी राघवस्य प्रिया सती वनसञ्चारकुशला ध्रुवमेष्यति जानकी अथवा मृगशाभाक्षी अथवा मृगशाभाक्षी वनस्यास्य विचक्षणा वनस्यास्य विचक्षणा अथवा मृगशाभाक्षी अथवा मृगशाभाक्षी वनस्यास्य विचक्षणा वनस्यास्य विचक्षणा वनमेष्यति सार्येह वनमेष्यति सार्येह रामचिन्तानुकर्षिता रामचिन्तानुकर्षिता वनमेष्यति सार्येह वनमेष्यति सार्येह रामचिन्तानुकर्षिता रामचिन्तानुकर्षिता अथवा मृगशाभाक्षी वनस्यास्य विचक्षणा वनमेष्यति सार्येह रामचिन्तानुकर्षिता रामशोकाभिसन्तप्ता रामशोकाभिसन्तप्ता सा देवी वामलोचना सा देवी वामलोचना रामशोकाभिसन्तप्ता रामशोकाभिसन्तप्ता सा देवी वामलोचना सा देवी वामलोचना वनवासे रता नित्यं वनवासे रता नित्यम् येष्यते वनचारिणी येष्यते वनचारिणी वनवासे रता नित्यं वनवासे रता नित्यम् येष्यते वनचारिणी येष्यते वनचारिणी रामशोकाभिसन्तप्ता सा देवी वामलोचना वनवासे रता नित्यम् येष्यते वनचारिणी वनेचराणां सततं वनेचराणां सततम् नूनं स्पृहयते पुरा नूनं स्पृहयते पुरा वनेचराणां सततं वनेचराणां सततम् नूनं स्पृहयते पुरा नूनं स्पृहयते पुरा रामस्य दयिता भार्या रामस्य दयिता भार्या जनकस्य सुता सती जनकस्य सुता सती रामस्य दयिता भार्या रामस्य दयिता भार्या जनकस्य सुता सती जनकस्य सुता सती वनेचराणां सततम् नूनं स्पृहयते पुरा रामस्य दयिता भार्या जनकस्य सुता सती सन्ध्याकालमनाश्यामा सन्ध्याकालमना श्यामा ध्रुवमेष्यति जानकी ध्रुवमेष्यति जानकी सन्ध्याकालमनाश्यामा सन्ध्याकालमना श्यामा ध्रुवमेष्यति जानकी ध्रुवमेष्यति जानकी नदीं चेमां शिवजलां नदीं चेमां शिवजलां सन्ध्यार्थे वरवर्णिनी सन्ध्यार्थे वरवर्णिनी नदीं चेमां शिवजलां नदीं चेमां शिवजलां सन्ध्यार्थे वरवर्णिनी सन्ध्यार्थे वरवर्णिनी सन्ध्याकालमना श्यामा ध्रुवमेष्यति जानकी नदीं चेमां शिवजलां सन्ध्यार्थे वरवर्णिनी तस्याश्चाप्यनुरूपेयम् तस्याश्चाप्यनुरूपेयम् अशोकवनिका शुभा अशोकवनिका शुभा तस्याश्चाप्यनुरूपेयम् तस्याश्चाप्यनुरूपेयम् अशोकवनिका शुभा अशोकवनिका शुभा शुभाया पार्थिवेन्द्रस्य शुभाया पार्थिवेन्द्रस्य पत्नी रामस्य सम्मता पत्नी रामस्य सम्मता शुभाया पार्थिवेन्द्रस्य शुभाया पार्थिवेन्द्रस्य पत्नी रामस्य सम्मता पत्नी रामस्य सम्मता तस्याश्चाप्यनुरूपेयम् अशोकवनिका शुभा शुभाया पार्थिवेन्द्रस्य पत्नी रामस्य सम्मता यदि जीवति सा देवी यदि जीवति सा देवी ताराधिपनिभानना ताराधिपनिभानना
पनिभानना यदि जीवति सा देवी यदि जीवति सा देवी ताराधिपनिभानना ताराधिपनिभानना आगमिष्यति सावश्यम् आगमिष्यति सावश्यम् इमां शिवजलां नदीम् इमां शिवजलां नदीम् आगमिष्यति सावश्यम् आगमिष्यति सावश्यम् इमां शिवजलां नदीम् इमां शिवजलां नदीम् यदि जीवति सा देवी ताराधिपनिभानना आगमिष्यति सावश्यम् इमां शिवजलां नदीम् एवं तु मत्वा हनुमान् महात्मा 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 प्रतीक्षमाणो मनुजेन्द्रपत्नी प्रतीक्षमाणो मनुजेन्द्रपत्नी प्रतीक्षमाणो मनुजेन्द्रपत्नी प्रतीक्षमाणो मनुजेन्द्रपत्नी अवेक्षमाणश्च ददर्श सर्वम् अवेक्षमाणश्च ददर्श सर्वम् अवेक्षमाणश्च ददर्श सर्वम् अवेक्षमाणश्च ददर्श सर्वम् सुपुष्पिते पत्रघने निलीनः सुपुष्पिते पत्रघने निलीनः सुपुष्पिते पत्रघने निलीनः सुपुष्पिते पत्रघने निलीनः एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमाणो मनुजेन्द्रपत्नी अवेक्षमाणश्च ददर्श सर्वम् सुपुष्पिते पत्रघने निलीनः इत्यार्षे इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकीये वाल्मीकीये आदिकाव्ये आदिकाव्ये चतुर्विंशतिसहस्रिकायां चतुर्विंशतिसहस्रिकायां संहितायां संहितायां सुन्दरकाण्डे सुन्दरकाण्डे अशोकवनिका विचयो नाम अशोकवनिका विजयो नाम चतुर्दशः सर्गः चतुर्दश सर्गः जानकीकान्तस्मरणम् जानकीकान्तस्मरणम् जय जय राम राम।